प्यारे भक्तों, आज सोमवती अमावस्या है। वैसे तो सोमवती अमावस्या के दिन माता पार्वती व बाबा भोलेनाथ की पूजा आराधना की जाती है, परंतु यह अद्भुत संयोग दीपावली पर बना है, इसलिए आज के दिन भगवान गणेश व माता लक्ष्मी जी की पूजा आराधना व लक्ष्मी गणेश जी के मंत्रों का जाप या श्रवण करना अत्यंत लाभदायक होता है। प्यारे भक्तों, आज हम आपको लक्ष्मी गणेश जी का जो दिव्य मंत्र सुनाने वाले हैं, वह मंत्र आर्थिक तंगी को दूर करने वाला है, कर्ज से मुक्ति दिलाने वाला है, व्यापार में अप्रत्याशित वृद्धि करने वाला है। प्यारे भक्तों, आइए धन की देवी माता लक्ष्मी व रिद्धि सिद्धि के प्रदाता भगवान गणेश जी का यह दिव्य मंत्र सच्चे मन से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक छोटा सा निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र का ज्ञान को सब्सक्राइब करके कमेंट में जय लक्ष्मी गणेश जरूर लिखें। प्यारे भक्तों, मंत्र इस प्रकार है। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं। कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ ददानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गी तमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया। लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया। लक्ष्मीगणेशं कनकाभमीडे। दन्ताभयचक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया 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 लक्ष्मीगणेशं कनकाभमीडे। दन्ताभयचक्रवरो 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 दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभयचक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभयचक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभयचक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ ददानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ ददानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे।